समव्यक्तसंभवम् अण्डस्यान्तस्तु मे लोकाः सप्तद्वीपा च मेदिनी। चतुर्दशोऽध्यायः। जीवस्य संसारहेतु तदुद्धरणप्रकारवर्णनं नाम चतुर्दशोऽध्यायः। प्रमाणार्थनिरूपणं प्रमाणस्य किम् उपयोगिता इति अस्य विवेचनम् आसीत्। तत्रादौ मुक्तिविषयः प्रश्नः पठ्यताम्। अज्ञानतिमिरप्लौषी ललाटन प्रोशिल ललाटनयनत्विषे नमस्ते त्रिपुराराते नमस्ते कविद्विषे मुख्य गौण विकल्पिताः पुरुषार्थश्रुतो मुख्यस्तत्र मुक्त्यभिसंहितः भगवत्ता मयि प्रोक्ता मुक्तिश्च त्रिपुरद्विषा तस्याश्च साधनं साक्षात् तत्त्वज्ञानं द्विधा स्थितं साधनं तस्य च प्रोक्तो धर्मो निरभिसन्धिकः भोजो विस्तरतः शंस मुक्तिं तां चन्द्रशेखर यतो यस्य च या मुक्तिस्तच्च मे द्वितयं वद न ह्यन्यं प्रष्टुमर्हामि त्वामृते सर्ववेदिनम्। अज्ञानरूप अंधकारस्य प्लौषी दाहकः ललाटनयनत्विषे ललाटनयन तादृशं अज्ञानतिमिरं दहति तादृशेन तादृश ललाट भाले यस्य नयनं तादृशे हे त्रिपुराराते हे अंतकविद्विषे मृत्युः यमस्य विद्विषः नमस्ते ते नमः। तो एतावता यत्किमपि श्रुतं विगते अध्याये तत्सर्वं संक्षेपतः अनूद्य इदानीं नारदः मुक्तिप्रकारं द्विप्रकारं मुक्तिविषयकं जिज्ञासते। सा मुक्तिः कस्य मुक्तिः कस्माच्च मुक्तिः। भूयो विस्तरतः शंस मुक्तिं तां चंद्रशेखर यतो यस्य च या मुक्तिः यतः मुक्तिः यस्य मुक्तिः या च मुक्तिः ये मुक्ति इत्यस्य यत् स्वरूपं तच्च मे द्वितयं वद नय्यन्नं पृष्ठमर्हामि इत्यादि अन्यत्र अस्मिन् विषये आचार्यत्वं यद्वा उपदेष्टत्वं भवद्रिते अन्यस्य कस्यापि नास्ति इति नारदवचनम्। अहिर्वज्ञः यतो यस्य तत्र आदौ यतः इति जीवस्वरूपः संक्षेपतः निरूपयति। अनादि अपरिच्छेद्य अनादिरपरिच्छेद्यश्चिदानन्दमय पुमान् भगवन्मय एवायं भगवद्भावितः सदा जीवस्य भगवच्छक्त्यंशलेशत्वम् या सा शक्तिर्महासत्ता विष्णोस्तद्धर्मधर्मिणी तस्या कोट्यर्बुदांशेन शक्ति द्वे कथिते तव भूतिश्चेति क्रिया चेति भाव्य भावक संगिते भूतिः सा क्रियया ज्वाला मरुदेव प्रणर्त्यते नाना भेदवती भूतेर्विभूते कथिता पुरा शुद्ध शुद्धिवशाद्वेधा शुद्धा सा बौद्धोदिता ओं शक्ति कालमय्यन्या उमान् सोजमुदीरितः। भगवतमयं भगवद्भावितं यच्चिदानन्दमयः यत् पुमान् पुरुषः वर्तते और तस्य या शक्तिः तस्य भगवतः पुरुषस्य या शक्तिः महासत्ता विष्णोः तद्धर्मधर्मी एतावता भगवद्भावितः सदा भगवन्मयं स एवायं यदि जीवः पुरुषः वा या विष्णोः तद्धर्मधर्मिणी या शक्तिः तस्याः कोटि अर्बुद अंशेन अर्बुदानां कोटि भागस्य अंशेन तस्य द्विशक्तिः कथ्यते भूतिशक्तिः क्रियाशक्तिश्च भाव्यभावकसंज्ञिते भूतिः भाव्यः क्रिया भावकः स भूतिः
कथम क्रियया भूतिः ज्वाला मरुदेव प्रणत्यते। ज्वाला दीपशिखा यथा मरुदेन वातेन प्रकम्पते नृत्यते चंचला भवति, तद्वत् सा भूतिः क्रियया प्रेर्यते प्रणर्त्यते प्रवर्तते इति पाठः श्रेष्ठतरः। नाना भेदवती भूतेर्विभूति कथिता पुरा शुद्ध द्वेधा शुद्धि सा बहुद्विता। अस्य विभूतिः नाम शक्तिः सा तस्याः अनेक विधाः प्रकाराः सन्ति। पुरा कथिता तस्य भूति इति द्वितीय तृतीय अध्याये भूतिः शुद्ध द्वेधा शुद्धा सा बहुदूदिता। तो शुद्धि तो मुख्यतः तस्य द्विधा भेदा शुद्ध भूति अशुद्धि भूति। तत्र शुद्धि भूति वर्णनम अशुद्धि भूति वर्णनम इति अध्याय द्वितीये अस्माभिः अधीतं विस्तरेण। शुद्धा सा बहुदोदिता, शुद्धा बहुप्रकारा वर्तते। पुं शक्तिः कालमयी अन्या अर्थात अशुद्धिवशात् अशुद्धा सा पुं शक्तिः। पुरा यः पुरुषः अनादि अपरिच्छेद इत्यादिभिः यः प्रोक्तः कालमयी अन्या पुमान् सोऽयमुदीरितः। तस्य कालमयी सा पुं शक्तिः पुरुषस्य शक्तिः स एव पुरुष इति कथ्यते। तस्य कालवश्यत्वात् संसार प्राप्तिः स एव पुरुषः कालशक्ति विकारस्थः तस्यैव कालशक्तिवशात् तस्य संसरणं भवति। सोऽयं शास्त्रीयमासाद्य मार्गं स्वेनाभिजायते। तो साधन निष्पत्त्या तस्य स्वरूपस्य आविर्भावः शास्त्रीयं मार्गम् आसाद्य स्वेन अभिजायते। शास्त्रीयं मार्गं तत्सृष्ट्वा तदेवानुप्राविशत् सैषा विधृति नाम एतद्द्वारा प्रापद्यत इत्यादि रूपेण ईश्वरः जीवकलया प्रविष्टः भगवान् इत्यपि श्रीमद्भागवते भागवते भी वर्तते। ईश्वरः जीवकलया प्रविष्टः भगवान् इति। तो तत्र सोऽयम् अयं कालशक्ति अयं पुरुषः शास्त्रीय मार्गम् आसद्य स्वेनाभिजायते, स्वयं स्वेन रूपेण अभिजायते। भगवान् देवदेवेश त्रिपुरान्तक शंकर कालशक्ति विकारस्य कथं संसरति ध्रुवम् कथं वो पायमासाद्य पुमान् स्वेनाभिजायते। अवश्य तत् कथं भवति इति अग्रे तस्य विस्तरः भवति। पुरुषः पुमान् स्वयं खेनोपजायते इत्यपि क्वचित् पाठः वर्तते। खेनोपजायते स्वेन उपजायते। तत्र हेतु भगवत स्वातंत्र्यस्य अपर्यनुयोज्यत्वम्। हिंदी टीकायां स्वयं संसार में उत्पन्न होता है। स्वेन रूपेण अभिसंपद्य स्वेन रूपेण नाम स्वेन यत्र ईश्वरः जीवकलया प्रविष्टः भगवान् इति रीत्या ईश्वर एव जीवकलया प्रविशति स्वकलया प्रविशति इत्येव स्वेन रूपेण अभिजायते इति अस्य तात्पर्यम्। भगवत स्वातंत्र्यस्य अपर्यानुयोज्यत्वम्। हरिवदनुवाच सर्वैरननुयोज्यं तत् स्वातंत्र्यं दिव्यमीशितुः अवाप्त विश्वकामोऽपि क्रीडति राजवद्वशी। तत्र हेतुः किमस्ति? स्वेन रूपेण कथम अभिजायते, कथम च जीवादिभावम् उरीकरोति अंगीकरोति। तो तत्र क्रीडते राजवद्वशी। राजवद्वशी स्वयं स्वराट अवाप्त विश्वकामोऽपि सर्वं तस्य ईश्वरे काम आप्तकामस्य का स्पृहा। कारिकाकारः वदति आप्तकामस्य का स्पृहा दैवस्येष स्वभावोऽयम् आप्तकामस्य का स्पृहा। तो स्वभाववशात् यद् दिव्यं स्वातंत्र्यम् ईशितुः अत्र हेतुः न तो यतो हि सर्वैर अननुयोज्यः केनचित् प्रेरितः ईश्वरः तत्र सृष्ट्यादि कृत्येषु न प्रवर्तते किंतु स्वेच्छया एव।
स्वस्मिन् यदा स्पंदशास्त्रे स्वस्मिन् स्वात्मस्वभित्तो कलयति धरणीम् आशिवान्तं जगत्या। तो स्वस्मिन् एव स्वात्मस्वभित्तो और स्वातंत्र्येण राजवद्वशी, यथा राजानः कश्चित् राजानः अपरः शासकः न भवति, हाँ। तथैव राजवत् सवशी आप्तकामोऽपि क्रीडति। तत् विश्व इति वा यस्य संवित्तिः क्रीडत्वेनाखिलं जगत् इति स्पन्दशास्त्रे प्रसिद्धम्। भगवत संकल्पस्य पंचधा विभागः। भगवता संकल्पः नाम यत्परोऽयं ग्रन्थः सुदर्शनः सत्यप्यनन्तरूपत्वे पंचधा स विजृम्भते। भगवतः यत् संकल्पः सुदर्शनः पारमात्मिकोपनिषद् वर्तते, तत्र पंचकृत्यं भगवतः महालक्ष्मी इति भगवतः शक्तिरेव पंचकृत्यपरायणा इति तत्र वर्णितम्। किन्तु अस्मिन् प्रसंगे यतोहि भगवतः संकल्पः सुदर्शनस्य एव तत्र भगवतः सुदर्शनस्य प्रसंगः वर्तते, तो भगवतः सुदर्शन नाम समाह्वयः यः संकल्पः स एव पंचधा विजृम्भते सति अपनन्तरूपत्वे। तस्य अनंत विभागाः सन्ति। सहस्र इति सहस्रार इति पर्यायः भवति, तद्मन्ये अत्र सहस्रार इति पर्यायः न दत्तम्। कस्य? सुदर्शनस्य। पुरा 12 कति विधाः पर्यायाः आसन्? तत्र 12 पर्यायाः विभूति सुदर्शनस्य हाँ। पर्यायाः आसन्। पंच प्राणो माया क्रिया, प्राणो माया क्रिया शक्ति भाव उन्मेष उद्यमः सुदर्शनस्य संकल्प शब्द पर्यायवाचकः। सदैव पर्यायवाचकः, किन्तु प्रसिद्धः पर्यायः अस्ति सहस्रार। सहस्रार। सहस्रारे सहस्र अरा इति सहस्र संख्या अत्र अभिप्रेतं नास्ति। सहस्र नाम अनंत अनंत शब्द। सहस्र शब्दो अनंतवाचकः। सहस्र शब्दः अनंतवाचकः। संकल्पो नाम यस्य सप्यनन्तरूपत्वे पंचधा अनन्तरूपत्वे सति अपि तस्य पंचविधा विजृम्भणं भवति। सृष्टिः, द्वितीयः स्थितिः, तृतीयः अन्तः, चतुर्थः निग्रह, पंचमः अनुग्रह। तो इदानीम् एकैकं कृत्वा अन्निग्रहादि मुखेन निग्रहपूर्वकं तस्य वर्णनं क्रियते। अग्रे पठ्यतां। निग्रह शक्त्या जीवस्य आकारादि तिरोधानम्। तिरोधानकरी शक्ति सा निग्रह समाह्वया पुमां संजीव संज्ञं स तिरोभावयति स्वयं आकारेश्वर्य विज्ञान तिरोभावन कर्मणा। तिरोधाय का पर्याय शब्द है। माया विद्या महामोहो महाकामिश्रमित्यपि तमो बन्धोत हृद्गन्धेरिति पर्यायवाचकाः। जीवाणुत्वादि
पठितम् पठितम्। जीवाणुत्वादि आकारस्य तिरोधानात् अणुत्वं पुंसयिष्यति। ऐश्वर्यस्य तिरोभावात् अकिञ्चित्करता स्मृता। पुंसो विज्ञानसङ्कोचात् अज्ञत्वं समुदाहृतम्। तिरोहितः पुमांच्छत्या विष्णुसङ्कल्परूपया। अणुः किञ्चित्करश्चेति किञ्चिज्ञश्चेति कथ्यते। अणुत्वादेर्मलत्वं बन्धत्वञ्च। मलत्रयमिदं प्रोक्तं बन्धत्रयमिदं बुधैः। तिरोधानं भवति हम्म। भगवतः या अत्र निग्रह तिरोधानकरी शक्ति निग्रह समाहवय अत्र मूले निग्रह शक्ति इति प्रोक्तम्। तो निग्रह एव तिरोधान पर्यायः। अन्यथा तो साधारणतया वैष्णवागमेषु सज्जनावन खल निग्रह इति भगवतः प्रयोजनम्। खल निग्रह सज्जना आवन सज्जनानां रक्षणम् और खलानां निग्रह। किन्तु आगमान्तरे अत्र निग्रह शक्तिरेव तिरोधानकरी शक्तिः। किं तिरस्कुर्वन्नेतत् स्वमपि वपुरीशस्तिरयति। तिरोधानकरीश्वरी तो तत्र तिरोधानम् एव तावत् अत्र अभिप्रेतमस्ति। अविद्या मल अणुत्वादिर्मलं बन्धत्वञ्च अविद्यादिर्मल मलवृद्धि मलविवृद्धि मलविवृद्धिर्भवति। या निग्रह समाह्वया शक्तिः सा एव तिरोधानकरी। सा एव तिरोधानकरी। और पुमांसम जीव संज्ञम पुरुषः यः जीव संज्ञां प्राप्तः तम ताम तिरोभावयति स्वयं तम तस्य ताम तिरोभावयति सा तिरोभावयति अर्थात तम जीव संज्ञम आवृणोति। आवृणोति। अन्यत्र वैष्णव शास्त्रेषु प्रभा विक्षेप आवरण शक्ति तदनन्तरं निग्रहानुग्रह शक्ति एव तिरोभाव। यद्वा जीवात् जीवकोशे जीवं निबध्य तस्मात् स्वात्मानं तिरोदधाति। तिरोभाव उभयधा भवति। स्वयं तिरोभावयति स्वयं तिरोभावः ये कस्मिन् अर्थे भवति प्रत्ययः परस्मैपदे अपि और आत्मनेपदे अपि भवति। तिरोभावादणुत्वं तिरोभावयति स्वात्मानं किम आवृणोति और जीवं वा आवृणोति अंधकारेण व्यामोहयति इति यावत् अर्थः। आकारैरैश्वर्य विज्ञान तिरोभावन कर्मणा कथम आकारैः जीव संज्ञां प्राप्तः पुरुषः अणुर्भवति तस्य विभुत्वं नश्यति ऐश्वर्यं नश्यति स सुखी दुखी कर्ता भोक्ता संसारी स्वात्मानं मनुते विज्ञानम् अल्पज्ञं भवति। तिरोभावन कर्मणा स जीवः पुरुषः कीदृशः भवति आकारै ऐश्वर्ये विज्ञानैः तस्य आकार नाम व्यापकत्वं विभुत्वम् ऐश्वर्यं विज्ञानं च तिरो एतेषां तिरोभावः भवति। अब तिरोभाव इत्यस्य अनेन किम् अभिप्रेतम् इति अग्रे वक्ष्यति। माया विद्या महामोहो महातामिश्रमित्यपि माया विद्या महामोह महातामिश्रम् तमः बन्धः हृदग्रन्थि सर्वाणि एतानि तिरोधान इति पदस्य पर्यायाः सन्ति। हृद्ग्रन्थिरपि क्षीयन्ते हृदयग्रन्थिः क्षीयते हृदयग्रन्थि तस्मिन् दृष्टे परावरे तस्मिन् दृष्टे परावरे तो तस्मिन् दृष्टे क्षीयन्ते हृदयग्रन्थिः तस्मिन् दृष्टे परावरे तो हृदयग्रन्थि कुतस्मात् आगता दिवाकर जी। हृदयग्रन्थिः गोस्वामी तुलसीदासः कथयति हृदयग्रन्थि चिज्जडयोर्ग्रन्थिः वर्तते।
जी जड़े चैतन्याभासः चैतन्ये जड़ाभासः अनेन भ्रमेण भ्रमः भ्रमवशात् ग्रन्थि ग्रन्थि नाम नास्ति किमपि मूर्छाय ग्रन्थिः नास्ति यदो जड़ अत्यन्तविरुद्धयोः तमप्रकाशवत् अत्यन्तविरुद्धयोः इतरेतरभावः अनुपपत्तिः चैतन्यं जड़ः न भवति जड़श्चैतन्यं न भवति उभयोः विरुद्ध तमप्रकाशविरुद्धस्वभावयोः अन्योन्य ग्रथनम् अपि न सम्भवति तो अतएव मायिकं ग्रन्थि हृदग्रन्थिः अपि तिरो यदानीम् ईश्वरः जीवात् स्वात्मानं तिरोदधाति तदानीं हृदयग्रन्थिः इदानीं स्वात्मानम् आविष्करोति यमैवैष वृणुते तनुं सां तेनैव लभ्यत एष आत्मा यदानीम् एष आत्मा तदानीं हृदयग्रन्थिः प्रमुच्यन्ते माया अपि तिरोधानम् अविद्या अपि तिरोधानं महामोह महामोह ये एकस्तु मोहः भवति पुत्र वित्त मम पुत्र वित्त कलत्रादिषु येषु सत्सु अहं भवामि येषु असत्सु अहं न भवामि इत्याकारको मोहः अपर महामोहः भवति यत् नित्यशुद्धबुद्धमुक्तः सन्नपि जीवः आत्मानं कर्ता विभुः अणुः सुखी दुखी संसारी इति आत्मानं भ्रमवशात् मनुते तद् महामोहः महा अग्रे अस्याभिमन्ये भविष्यति एकैकस्य अग्रे विस्तरः भविष्यति महातामिश्रमत्यपि महातामिश्रं माया अविद्या महामोह बन्धः हृदग्रन्थि इति पर्यायवाचकाः सन्ति कस्य तिरोधानस्य अत्र तिरोधायकपर्यायशब्दाः तिरोधानक्रियायाः तिरोधायकत्वगुणविशेषस्य पर्यायाः आकारस्य तिरोधानात् अणुत्वं पुंसयिष्यते ऐश्वर्यस्य तिरोभावात् दशमे श्लोके यत् प्रोक्तम् आकार ऐश्वर्य विज्ञान त्रिश्रीणां तत् आकारस्य तिरोधानम् अणुत्वम् ऐश्वर्यस्य तिरोधानम् अकिञ्चित्करत्वम् अत्र अकिञ्चित्करत्वम् किञ्चित्करत्वम् उभयत्र एक एव अर्थः समान एव किमपि कर्तुं शक्तः न भवति तिरोभावात् और तिरोभावात् किञ्चिदेव कर्म कर्तुं समर्थः भवति तो उभयत्र सुसंगतम् ऐश्वर्यस्य तिरोभावात् पुंसो विज्ञान संकोचादज्ञत्वं समुदाहृतं विज्ञानस्य ये अस्य आकारस्य संकोचः स्पष्टम् ऐश्वर्यस्य तिरोधानम् एवं विज्ञानस्य तिरोभावेन अज्ञत्वम् अज्ञत्वं नाम किंचित् ज्ञत्वं पुंसो विज्ञान संकोचात् अज्ञत्वं समुदाहृतं तिरोहितः पुमान् शक्त्या विष्णु संकल्प रूपया अणुः किंचित् करञ्चेति किंचित् ज्ञ इति कथ्यते यत् अज्ञत्वं यत् प्रोक्तम् अज्ञत्वम् एव किंचित् ज्ञत्वम् उपरि यत् अष्टादशमे श्लोके अकिञ्चित्करत्वं यत् प्रोक्तं तत् किञ्चित्करत्वम् एव अकिञ्चित्करत्वं किञ्चित्करत्वं उभौ समानार्थकौ किञ्चिदपि कर्तुं न असमर्थः किञ्चिदेव कर्तुम् असमर्थः तत्र उभयविधः तिरोधानं भवति अणुत्वादेर्मलत्वं बन्धत्वं च अनेन अणुभावेन यत् आकारेण यत् तिरोधानं भवति संकोचः भवति तेन किं भवति मलत्रयमिदं प्रोक्तं बन्धत्रयमिदं बुधैः तो इत्येव मलत्रयं प्रोक्तं मलत्रयं यत् तत्र आणवमलं यत् प्रोक्तं आणव मायीय कर्मण इति मलत्रयं यत् प्रोक्तं तदैव ऐश्वर्यस्य तत्र आणवम् आकारस्य संकोचम् आणवं मलम् ऐश्वर्यस्य संकोचः मायिकं मलम् और विज्ञानस्य संकोचः कर्मणं मलम् तत्र किंचित भेदः अन्यत्र तंत्रसारादौ यत् आणवादीनि यथा परिभाषिताः मलान् तस्मात् किंचित भेदः समायाति
मलत्रयमिदं प्रोक्तं बन्धत्रयमिदं मुनैः। मलत्रयम् एव बन्धत्रयं भवति। अविद्यादिभिर्मलविवृत्तिः। पठ्यते। तिरोभावनशब्दैवं वैष्णव्या बन्धमेयुषः अविद्यास्मात् विरागाद्य मलं समुपचिन्वते इष्टान् तिरोभावन शक्त्या एवं वैष्णव्या तिरोभावन शक्त्या बंधम येयुषः बंधम प्राप्तम जीवः अविद्या अस्मिता अस्मित्व रागाद्या मलमुपचिते। अतः तत् क्लेश इति पदेन मलम् एव अत्र विपरीतम्। अविद्या अस्मिता रागद्वेषा अभिनिवेशः। अविद्या अस्मिता रागद्वेषाभिनिवेशाः इति मलं समुपचिन्वते। तेन जीवस्य अविद्यावशात् अविद्या अस्मिता विद्या अग्रे वक्ष्यति यद्वा पतंजल मुनेः यथा परिभाषितं तद्वदेव अविद्या इत्यादीनाम् अर्थः ऊहनीयः। अविद्या अविद्या अस्मिता रागद् अविद्या भवति अशुचिनि अशुचि देह इत्यादौ यत् अभिनिवेशः अहं मम इत्यादि तस्य अविद्या इति नाम। अस्मिता अहं भावः, अस्मित्वः, रागः सुखानुशयी, द्वेषः दुःखानुशयी, ये सर्वाणि एतानि मलानि अविद्यया तिरोधानशक्त्या उपजीयन्ते समुचिन्वते तस्य वृद्धिं प्राप्नुवन्ति। अविद्या अस्मिता रागद्वेषा अभिनिवेशः। रागः भवति अस्मिता अहंकारः, अविद्या अशुचि शरीरादौ शुचिः शुचित्व आत्मबुद्धिः यद्भवति तस्य नाम अविद्या। रागः भवति सुखानुशयी रागः, दुःखानुशयी द्वेषः इत्यादि ये क्लेशाः कथं भवन्ति अत्र वैष्णवशास्त्ररीत्या वैष्णव्या तिरोभावनशक्त्या एवं जीवः अर्थात दैव पुरुषः जीवभावमापन्नः बद्धः भवति और अविद्या अस्मिता रागद्वेषादीनाम् आद्या इति आदि इति पदेन रागद्वेष अभिनिवेश इति द्वेष अभिनिवेश इति उभयोः अधिकं ग्रहणं क्रियते। तन्मलं सम्पचिन्वते मलेन मली भूय एव मलीमसा भवति। आदौ तु आकारस्य ऐश्वर्यस्य विज्ञानस्य संकोचेन आणवादिमलत्रयम् उपचीयते। तदनन्तरम् अनया एव तिरोभावनशक्त्या अविद्या अस्मिता रागद्वेष विनिवेशः क्लेशरूपमलं समुपचिन्वते। इष्टानिष्टप्राप्तिपरिहारेच्छा अग्रे पृच्छति। निष्यादि क्लेशितः क्लेशैः अविद्यादिभिरीशैः नुन्न प्रेप्सा विहासाभ्याम् आगमानानुसम्पतन् इष्टार्थप्राप्यते निष्ठ विघाताय च लालसः कर्म तत्कुरुते कामी शुभाशुभफलोदयम् कर्मवशात् जात्यायु भोगप्राप्तिः। क्लिश्यद्भिः इति स्पष्टम्। क्लेशितः क्लिश्यद्भिः बंध मलेभ्यः क्लिश्यद्भिः क्लेशितः क्लेशैः अविद्यादि उक्तेभ्यः पंचभिः ईदृशैः नुन्नः प्रेप्सा जिहासाभ्यां नुन्नः नष्टः प्रणष्टः प्रणुन्न प्रेप्सा प्राप्तुमिच्छा इप्सा जिहासा हातुमिच्छा तेभ्यः तस्य इष्टपरिहार अनिष्टपरिहार इष्टप्राप्ति इच्छा एव तस्य नश्यति। आगमान् अनुसम्पतन् आगमशास्त्रम् अनुसम्पतम् आगस्य हिन्द्यां कीदृशः अनुवादः अस्ति?
जिहासा प्रेप्सा जिहासाभ्याम जिहासा माया में जीव के परित्याग से अभिप्रेरित होकर अपने इष्टार्थ की प्राप्ति के लिए तथा अनिष्ट निवारण की अविद्या क्लेशों को प्राप्त करता हुआ वह जीव प्रेप्सा तथा जिहासा से अभिप्रेरित होकर अपने इष्टार्थ की प्राप्ति के लिए तथा अनिष्ट निवारण की इच्छा करता हुआ कामनावश शुभाशुभ फल देने वाले उन कर्मों को करता है। अच्छा, प्रणुन्नः नुन्न, ये तो नुन्नः नुन्न सारा नुन्नः तो क्षोध इति नाशे अर्थे भवति। प्रेप्सा नुन्नः प्रेप्सा जिहासाभ्यां नुन्नः ईदृशैः नुन्न च नुन्नः इत्यस्य नुदप्रेरणे निष्ठायां नुन्नः नुत्नः नुद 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 प्रेरणे इति धातोः कृतान्त तवतु कृतान्त प्रत्यये निष्ठा नुन्नः नुन्नः क्लेश कर्म अविद्यादिभिः ईदृशैः नुन्नः सप्रेप्सा जिहासाभ्याम आगमान अनुसंपतन आगमानुसारी तत्तत् चेष्टाम उपायान करोति इष्ट परिहाराय अनिष्ट परिहाराय इष्ट प्राप्त्यर्थम् इष्टार्थ प्राप्तये अनिष्ट विघाताय च लालसः कर्म तत्कुरुते कामी शुभाशुभ फलोदयम् अर्थात तत् कर्मसु स तस्य इष्टार्थ प्राप्तये अनिष्ट विघाताय कर्मसु आगमोक्तेषु कर्मसु स प्रेरितः प्रेर्यते। कर्मवशात् जात्यायुर्भोग प्राप्ति। जात्यायु प्राप्ति ही अग्रे न ततः कर्म विपाकस्थः शुभाशुभ विमिश्रितान् जात्यायुरग्नबन्धान् स प्राप्नोति विधिचोदितः सुखादिवासनास्तास्ताः सञ्चिनोति शनैः शनैः एषा निग्रहशक्तेस्तु तिरोधान परम्परा। तिरोधाने सहकारिका तिरोधान सहकारिता हम अंशो यो कालशक्त्याख्यो भूते समनुवर्तिनौ तापुंसस्थिरो भावं तनुते निग्रहात्मिका। एवं निग्रह शक्तिस्तु तिरोधान परंपरा। अत्र निग्रह शक्ति ही एव प्रमुखम तस्य तिरोधान परंपरा एवं भवति सुखादि वासनास्तास्ता संचिनोति शनैः शनैः अर्थात कर्मफल बंधे स तु अत्यधिकं लिप्तः जायते सुखादि वासनास्ताता संचिनोति शनैः शनैः सर्वो प्राणी सर्वेपि जनाः सुखं मे भूत् दुःखं मे मा भूत् इति एव सदैव एवमेव स जानाति तस्य हृदयतः एवमेव इच्छति। सुखादि वासनास्तास्ता संचिनोति शनैः शनैः एषा निग्रह शक्तिस्तु तिरोधान परंपरा तिरोधाने सहकारी कारणम अंशो यो कालशक्त्याख्यो भूते समनुवर्तिनो ताभ्यां पुंसस्थिरो भावं तनुते निग्रहात्मिका। कालशक्त्याख्यौ यः अंशः यत्पुरा अंशः प्रोक्तं कोटि अर्बुदस्य कोटि कोटि अंशः हाँ हाँ हेलो सर, कोई आपसे मिलने आए हैं बाहर से, गुरु जी से मिलना चाहते हैं। मैंने भेज दिया। ओहो हाँ जी पठ्यताम्। शिष्टादीनां संचित कर्म मूलकत्वम् अजस्यत्वनया शक्त्या तिस्रसृष्ट्यादिशक्तयः संचिते
न प्रवर्तन्ते तैश्चै कर्मभिरुवृजितैः। सृष्ट्यादीनां संचित कर्म मूलत्वम। तो तिरोधाने से एतावता तस्य सुख सर्व अनर्थ निवृत्ति और सुख प्राप्ति इति चेष्टया तस्य किं भवति कर्मसु प्रवृत्तिर्भवति। कर्मसु प्रवृत्तः सः प्रवृत्तः सन् किं करोति कर्मसु प्रवृत्त्या स तिरोधाने तस्य किं भवति कर्मणां सञ्चयः भवति। एवं नानाविधानां जीवानां समष्टिकर्मणा सञ्चितकर्मभ्यः सृष्टिप्रक्रिया प्रचलति। आदौ तिरोधानः तिरोहितः जीवः पुरुष एव जीवभावं प्राप्तः स्वात्मानं तिरोधात्। स एव तिरोधानः तस्यैव तिरोधानवशात् सः पञ्चकञ्चुकेभ्यः मलेर आणवादिमलेभ्यः लिप्तः भवति। तदनन्तरं तस्य अविद्या किम् अविद्यास्मिता रागद्वेष अभिनिवेशादिभ्यः तस्य श्लेषः भवति। तेन तस्य सर्वानर्थनिवृत्ति परमानन्दप्राप्त्यर्थं स चेष्टते। तया चेष्टया कर्मणां परंपरा आरभ्यते। कर्मणां परंपरया कर्मणां या परंपरा भवति कर्म परंपरया स तु पुनः तस्य सृष्टिर्भवति। यावत् मोक्षः न भवति हम किञ्चित् कालानन्तरम् आगच्छामः।
हेलो दिवाकर जी। हेलो, हाँ सुनो ना। जी महाराज। हाँ सब। हाँ? और सब कैसे हैं? हाँ सब चल कृपा रहा है। और ठीक ठाक। है? हाँ सब ठीक ठाक चल रहा है। हाँ ठीक है, ओके। ठीक।
ओके। हाँ, दिवाकर जी, दिवाकर जी। जी जी बोलो महाराज। अच्छा, हमारे यहाँ कोई अभी थोड़े से अतिथि आए हैं, ठीक है, सो मैं अच्छा थोड़ा सा विश्राम लेता हूँ। ठीक है, ओके ओके, ठीक है, नमस्कार। दिवाकर महाभागाः सन्ति। जी जी स्वामी कश्चित् अतिथिः आगतः। जी जी। ये भवतां पार्श्वे ग्रन्थः नास्ति किम्? हरिबुद्धन्यसंहिता नास्ति। हरिबुद्धसंहिता जी नास्ति। इमे गताः येषां गृहे अतिथयः समागताः। अच्छा अच्छा अच्छा, हेतुना। केवी कृष्णन जी। जी तिरोधाने सहकारी कारणं यत् तिरोधान निग्रह शक्तिः तिरोधान परंपराया प्रोक्ता तस्मिन् किं सहकारी जीवस्य तस्य तिरोधान इत्यस्य संकोच जीवस्य ज्ञान क्रिया आकार इत्यादीनां संकोचस्य परंपरायां सहकारिणः किं भवति सहकारी किं भवति इति अंशयो कालशक्त्याख्यो। कालशक्तिः कालः भूतेः समनुवर्तिनौ ताभ्यां पुंसतिरोभावं तनुते निग्रहात्मिका। कालः और शक्तिः कालशाक्त्याख्यः यत् विभूतेः अंशद्वयं वर्तते ताभ्यां तिरोभावं भवति। तनुते तिरोभावः तिरोभावे सहकारित्वं भवति। अजस्य त्वनया शक्त्या तिस्रः सृष्ट्यादिशक्तयः संजितैः संप्रवर्तन्ते तैः कर्मभिरूर्जितैः। अजस्य तु अनया शक्त्या अनया कालशक्त्या तिस्रः सृष्ट्यादिशक्तयः सृष्टि स्थिति लय इति शक्तयः भवन्ति संजितैः संप्रवर्तन्ते तैः कर्मभिरूर्जिते। यत् पुरा जीवस्य कर्मसु प्रवृत्तिः प्रोक्तम्। कर्मसु प्रवृत्तिः कथम्? अनर्थ निवृत्तिः और अभीप्स प्राप्त्यर्थम। अनर्थ निवृत्तिः आनंद प्राप्त्यर्थम यद् जीवानां कर्मसु प्रवृत्तिर्भवति तेषा तस्याः सा प्रवृत्तिः तैः कर्मभिरूर्जितैः संचितैः कर्मभिः प्रवर्तन्ते। अजस्य अनया शक्त्या या शक्तिः तिरोधाने सहकारी कालशक्तिः वर्तते तया प्रेरिताः कर्मभिरूर्जितैः जनाः जीवाः तेषु तेषु कर्मसु प्रवर्तन्ते। सहेतुकस्य बन्धस्य अनादित्वं। तो ये बन्धः कुतस्मात् आगतः इति बन्धो अनादिरयं प्रोक्तो बन्धहेतुश्च नादिमान्। यदा पुरा अस्य कृते भाष्यकारेण भगवता प्रोक्तं कि यथा तप्त अयः पिण्डः कस्यचित् गृहे हस्ते दद्यात् तप्तं लौहपिण्डं कस्यचित् हस्ते दद्यात् स तु न विचारयति कि केन तप्तं कियत् तप्तम् अस्मिन् दाहकत्वं कुतस्मात् आगतः। तदानीं विचारः न भवति, स तं उत्सृजति एव। एवमेव बन्धः कुतस्मात् आगतः कुतस्मात् बन्धस्य हेतुः किं वर्तते तत् न मीमांसनीयम्। यदि शाङ्करद्वैते प्रक्रिया वर्तते
किंतु जी। अयम बंधः अनादि, अर्थात अस्य आदिः नास्ति। प्रोक्तो बंध हेतुश्च नादिमान्, बंधः अपि अनादिः और बंधस्य हेतुरपि आदिमान् नहीं। अनादिः यस्य आदिः नास्ति। जी। अनादित्वं नाम शान्तत्वं न भवति, अनन्तत्वं न भवति। यद्यद् अनादिः तत्तत् अनन्तम् इति नास्ति नियमः। जी। अयं बन्धः अनादि अर्थात नैव जातः। बन्धः अनात्मभूते देहादौ आत्मबुद्धिस्तु देहिनां सा बन्धस्तत्कृतो मोक्षः बन्धमोक्षौ न विद्येते नित्यमुक्तस्य चात्मनः। आत्मदृष्ट्या बन्धः अपि नास्ति मोक्षः अपि नास्ति। तत्र अनादिमत्ता अनया अनया दृष्ट्या अनादिमत् इति प्रोक्तम्। अनादिनाम अनादिकालात् जीवः बद्धः इति नास्ति, नो चेत् अनिर्मोक्षप्रसङ्गः स्यात्। जी। बंध हेतुश्च नादिमान्, यथा बंधः अनादि आदि आदिरहितः तद्वत् बंधस्य हेतुः अपि आदिमान् नास्ति। बंधस्य हेतुः अपि आदिमत्ता नास्ति। बद्ध जीवे भगवत कृपा आविर्भावः। एवं संस्कृति चक्रस्ते भ्राम्यमाणे स्वकर्मभिः जीवे दुःखाकुले विष्णोः कृपा कापि उपयुज्यते। तत्र पृच्यते संस्कृति चक्रे भ्राम्यमाणे स्वकर्मभिः भ्राम्यमाणे जीवे दुःखाकुले। यद् ईश्वरस्य अभिमानद्वेषित्वात् दैन्यप्रियत्वात् च इति नारदभक्तिसूत्रे लिखितम्। ईश्वरः दैन्यम् इच्छति। जी। ईश्वरस्य दैन्यप्रियत्वात् अहङ्कारद्वेषित्वात् दैन्यप्रियत्वात् च ईश्वरः अहङ्कारं द्विषति और दैन्यम् इच्छति। तो यदानीं संसृतिचक्रे भ्राम्यमाणः स्वकर्मभिः भ्राम्यमाणाः जीवादयः अत्यन्त दुःखेन आकुलाः भवन्ति, तदानीं विष्णोः कापि कृपा उपजायते। एतावता तिरोधानं उक्तम्। चतुर्थः कृत्यं पंचमः अनुग्रह कृत्यम् अग्रे वक्ष्यते। तो तत् अनुग्रह सा कापि कृपा कथम उपजायते, करुणा ईश्वरस्य कथम भवति, तदग्रे कृपाया अनुग्रह शक्तिपात रूपत्वम्। तो कृपा ईश्वरानुग्रह शक्तिपात रूपेण एव जीवान् कृतार्थी करोति। जीवानां शक्तिपात रूपेण भगवत्कृपायाः भगवदनुग्रहस्य प्राप्तिर्भवति, तेन भवति मोक्षः इत्यस्य अस्मादग्रे श्वः ध्येष्यामः। जी। ओम यं ब्रह्मा वरुणेन्द्र रुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यां तं न विदुःसुरासुरगणाः देवाय तस्मै नमः। प्रणम्यन्ते स्वामी। नारायण। नेत्रतन्त्रं श्वः अन्ये जनाः न आगच्छन्ति, तेपि सूचितव्या। जी। रामसलाई जी इदानीं दिल्लिकायामेव सन्ति। अहं न जानामि। चित्रकूटे वा प्रस्थितः, तानपि सूच्यतां। दिल्ल्यामेव वर्तन्ते। सूच्यतां स्वामिना कथ्यते यत् चतुःपञ्चजनाः जनेषु सत्स्वेव पाठः सम्यक् चलति। जी। अच्छा, नारायण। प्रणम्यन्ते। अरे चाय पड़ता नहीं बना।